श्री वृंदावन बिहारी लाल की जय। आइए हम और आप मिलकर के श्रीमद् भागवत जी के महात्म्य के पंचम अध्याय में प्रवेश करते हैं। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ पंचमोऽध्यायः। सूत उवाच पितर्युपरते तेन जननी ताडता भृशं को वित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्यसन्त्रासा जनन्या पुत्रदुःखतः कूपे पातः कृतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः। धुन्धुकारी गृहे तिष्ठत् पञ्चपर्णवधूभृतः अत्युग्रकर्मकर्ता च तत्पोषणविमूढधीः। एकदा कुटलास्तास्तु भूषणन्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संवृत्य वित्तं भीष्म पुनर्गतः ताभ्यो यत्सत्स्वस्त्राणि भूषणानि कियन्ति च बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो विचारयन् चौरं करोत्यशौ नित्यमतो राजा गृहीष्यति वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम् अतोऽर्थगुप्तये गूढमस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति ता निश्चयं कृत्वा सुप्तं सम्बध्य रश्मिभिः पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः त्वरितं न ममाराशौ चिन्तायुक्तास्तदा भवन् तप्ताङ्गारसमूहाश्च तन्मुखे हि विचक्षिपुः अग्निज्वालातिदुःखेन व्याकुलो निधनं गतः तं देहं मुमुचुर्गर्ते प्रायः साहसिकाः स्त्रियः न ज्ञातं तद्रहस्यं तु केनापीदं तथैव च लोकैस्पृष्टा वदन्ति स्म दूरं यातः प्रियो हिनः आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः विश्वासे यस्थितो मूढः स दुःखैः परिभूयते सुधामयं वचो यासां कामिनां वृषवर्धनं हृदयं क्षुरधाराभं प्रियः को नाम योषितां संवृत्य वित्तं तायाताः कुटला बहुभर्तृकाः धुन्धुकारी बभूवातः महान् प्रेतकुकर्मतः भात्यारूपधरो नित्यं धावन् दशदशोऽन्तरं शीतातपपरिक्लिष्टो निराहारः पिपासितः न लेभे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकादबुध्यत अनाथं तं विदित्वैव गया श्राद्धमचीकरत् यस्मिंस्तीर्थे तु संयाति तत्र श्राद्धमवर्तयत् एवं भ्रमन्स गोकर्णः स्वपुरं समुपेयवान् रात्रौ गृहाङ्गणे सुप्तमागतो लक्ष्यतः परैः तत्र सुप्तं स विज्ञाय धुन्धकारी स्वबान्धवं निशीथे दर्शयामाश महारौद्रतरं वपुः शकृन्मेषः सकृद्धस्ति सकृच्च महिषो भवत् सकृदिन्द्रः सकृश्चाग्निः पुनश्च पुरुषो भवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्याथ्यतमब्रवीत् गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामिमान् किं वा प्रेतः पिशाचो वा राक्षसोऽसीति शंशनः सूत उवाच
एवं पृष्टस्तदा तेन ररोदोच्चैः पुनः पुनः असक्तो वनचोच्चारे संज्ञामात्रं चकारः ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत् तत्सेकहतपापोऽसौ प्रवक्तुमुपचक्रमे प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्धकारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं वाताहारेण जीवामि देवाधीनफलोदयात् अहो बन्धो कृपासिन्धो भ्रातर्मामासु मोचय गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत् गोकर्ण उवाच त्वदर्थं तु गयापिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गया श्राद्धान्न मुक्तिश्चेद् उपायो नापरस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरं प्रेत उवाच गया श्राद्धसतेनापि मुक्तिर्मे न भविष्यति उपायमपरं किञ्चित् त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतसाध्यैर्न मुक्तिश्चेत् असाध्यं मोचनं तव इदानीं तु निजं स्थानं आतिष्ठ प्रेतनिर्भयः तन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च धुन्धकारी निजस्थानं तेनादिष्टस्ततो गतः गोकर्णश्चिन्तयामाश तां रात्रिं न तदध्यगात् प्रातस्तमागतं दृष्ट्वा लोकाः प्रीत्या समागताः तत्सर्वं कथितं तेन यज्जातं च यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान् ततः सर्वैः सूर्यवाक्यं तन्मुक्तौ स्थापितं परं गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा तोभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं तच्छ्रुत्वा दूरतः सूर्यः स्फुटमुत्यभ्यभाषत श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु इति सूर्यवचः सर्वैः धर्मरूपं तु विश्रुतं सर्वे ब्रवन् प्रयत्नेन कर्तव्यं सुकरं त्वदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रावणार्थाय देशग्रामाज्जनाययुः पंगवद्धवृद्धवन्दाश्च तेऽपि पापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारिकः यदेवासनमास्थाय गोकर्णो कथयत्कथान् स प्रेतोऽपि तदा यातः स्थानं पश्यन्यतस्ततः सप्तग्रन्थियुतं तत्रापश्यत्कीचकमुच्छ्रितं तन्मूलच्छिद्रमाविश्य श्रवणार्थं शतो यशौ वातरूपी स्थितिं कर्तुमशक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टमाख्यानं धेनुजो करोत् दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः वंशैकग्रन्थिभेदो भूत् सशब्दं पश्यतां सतां द्वितीयेऽह्नि तथा सायं द्वितीयग्रन्थिभेदनं तृतीयेऽह्नि तथा सायं तृतीयग्रन्थिभेदनम् एवं सप्तदिनश्चैव सप्तग्रन्थिविभेदनं कृत्वा स द्वादशस्कन्ध सर्वणात् प्रेततां जहौ
दिव्यरूपधरो जातस्तुलसीदाममण्डितः पीतवासाघनश्यामो मुकुटिकुण्डलान्वितः ननाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत् त्वयाहं मोचितो बन्धो कृपया प्रीतकश्मलात् धन्या भागवती वार्ता प्रेतपीडाविनाशिनी सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते अस्माकं प्रलयं सद्यः कथा चेयं करिष्यति आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिः कृतं सर्वणां विदहेत् पापं पावकसमिधो यथा अस्मिन् वै भारते वर्षे सुरभिर्देवसंसदि अकथा श्रवणात् पुंसा निष्फलं जन्म कीर्तितं किं मोहतो रक्षतेन सपुष्टेन बलीयशा आद्रवेण शरीरेण सुखशास्त्रकथां विना अस्थिस्तंभं स्नायुबद्धं मांसशोणितलेपितं चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीशयोः जराशोकविपाकार्तं रोगमन्दिरमातुरं दुष्पूरं दुर्धरं तुष्टं सदोषं क्षणभङ्गुरं क्रमे बिडभस्मसंज्ञान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतोऽयं साधयेन्नहि यत्प्रातः संस्कृतं चान्यं सायं तच्च विनश्यति तदीयरससम्पुष्टे काये का नाम नित्यता सप्ताहश्रवणाल्लोके प्राप्यते निकटे हरिः अतो दोषनिवृत्त्यर्थमेतदेव हि साधनं बुद्बुदा एव तो येषु मशका एव जन्तुषु जायन्ते मरणायैव कथाश्रवणवर्जिताः जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तदा चित्तग्रन्थिभेदः कथाश्रवात् विद्यते हृदयग्रन्थे छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते संसारे कर्दमालेप प्रक्षालनपटेयसि संसारे कर्दमालेप प्रक्षालनपटेयसि तथा तीर्थे स्थिते चित्ते मुक्तिरेव बुधि स्मृता एवं प्रवति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरद्दीप्तिमण्डलं सर्वेषां पश्यतां भेजे विमानं धुन्धुलीश्रुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलाः आनीतानि विमानानि न तेषां युगपत्कुतः श्रवणं समभागेन सर्वेषामिह दृश्यते फलभेदः कुतो जातः प्रब्रवन्तु हरिप्रियाः हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वैर्न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानद सप्तरात्रमुपश्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरचित्तकृतं वृषम् अदृढं च हतं ज्ञानं प्रमादेन हतं श्रुतं संदिग्धो हि हतो मंत्रो व्यग्रचित्तो हतो जपः अविष्णवो हतो देशो हतं श्राद्धमपात्रकं हतमश्रोत्रिये दानमनाचारं हतं कुलं विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषजयश्चैव कथायां निश्चला मतिः एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवम् गोकर्ण तव गोविन्दो गोलोकं दास्यति स्वयम् एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनाः
श्रावणे मासि गोकर्णः कथामुचे तथा पुनः सप्तरात्रवतीं भूयः श्रवणं तैः कृतं पुनः कथा समाप्तौ यज्जातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च हरिराभिर्बभूवः जयशब्दा नमः शब्दस्तत्राशन् बहवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षास्तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्र्यात् करोत्सौ सदृशं हरिः श्रोत्रीन्यान् घनश्यामान् पीतकौशेयवाशसः किरीटिनः कुण्डलिनस्तथा चक्रे हरिक्षणात् तद्ग्रामे ये स्थिता जीवा आश्वचण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपवल्लभं कथाश्रवणतः प्रीतो निर्ययौ भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण संगता तथा कृष्णेन ते नीता गोलोकं योगिदुर्लभं यत्र सूर्यस्य सोमस्य सिद्धानां च गतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवा ब्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्चितम् कर्णेन गोकर्णकथाक्षरो यैः पीतस्य ते गर्भगता न भूयः वाताम्बुपर्णाशनदेहशोषणैस्तपोभिरोगैश्चिरकालसूचितैः योगैश्च संयान्ति न तां गतिं वै सप्ताहगाथा श्रवणेन यान्ति यान् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानन्दपरप्लुतः आख्यानमेतत्परमं पवित्रं श्रुतं सकृद् वै विदहेदिघौघम् श्राद्धे प्रयोक्तं पितृतृप्तिमावहेन् नित्यं सुपाठादपुनर्भवं च। इति श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये गोकर्ण मोक्ष वर्णनम नाम पंचमोत्सवः। श्री बालकृष्ण चरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। कल हम और आप सभी मिलकर भागवत जी के महात्म्य के षष्ठम अध्याय में प्रवेश करेंगे। जय श्री कृष्ण।